बालमोदिनी अभिमानधनः कविः चन्दनकुमारः। राजा मानसिंहः कदाचित् वेषान्तरं धृत्वा कवेः कुम्भनदासस्य गृहम् अगच्छत्। तदवसरे कविः क्वापि प्रस्थातुम् उद्यतः सन् पुत्रीम् अवदत्, वत्से तिलकं धर्तव्यम्, अतः दर्पणम् आनय इति। पुत्री दर्पणम् आनेतुम् उद्यता, तावता अनवधानात् दर्पणः हस्तात् च्युतः सन् अधः अपतत्, भग्नः च। एतद्दृष्ट्वा कविः अवदत्, वत्से अलं विषादेन एकेन विशालमुखेन पात्रेण जलम् आनय, जले मुखं दृष्ट्वा अहं तिलकं धरिष्यामि इति। पुत्री तदानुगुण्येन जलम् आनीतवती। कविः जले स्वमुखं दृष्ट्वा तिलकं धृत्वा प्रकोष्ठात् बहिः आगतवान्। वेषान्तरं धृतवान् राजा एतत् सर्वम् अपश्यत्। कविना सह किञ्चित् सम्भाष्य सः ततः निर्गतः। अनन्तरदिने राजा सुवर्णपट्टिकाभिः परिवृतं दर्पणम् आनीय कवये दत्त्वा, कविवर्य, मदीयम् एकं लघु उपायनम् एतत् इति अवदत्। तदा कविना अवगतं, ह्यः राजा एव वेषान्तरं धृत्वा आगतः आसीत् इति। सः राजानम् अवदत्, महाराज, ह्यः भवान् वेषान्तरं धृत्वा आगतः आसीन्ननु? भवान् मम गृहम् आगच्छति यत् तत्तु महते सन्तोषाय। किन्तु इति किमर्थमुच्यते? मम गृहं प्रति आगमनसमये रिक्तहस्ततया आगन्तव्यम् इति मम अपेक्षा। अहं सरस्वती कृपाम् अपेक्षे, न तु लक्ष्मी कृपाम्। एतादृशानि उपायनानि मम चित्तशान्तिं नाशयन्ति इति विनयेन अवदत् कविः। अनेन धनाभावमयं जीवनम् अपरिहार्यतया न याप्यते। तादृशात् जीवनात् एव सन्तुष्टिः अस्य, लोभमोहादयः अस्य न भवन्ति कदाचिदपि इति चिन्तयन् राजा सेवकं सूचितवान्, उपायनं प्रतिनीयताम् इति। कुम्भनदासः मम राज्ये वसति यत् तत्तु मम महते गौरवाय इति सर्वदा वदति स्म सः।